श्रीदत्तात्रेयस्तोत्र जटाधरं पाण्डुराङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे अस्य श्रीदत्तात्रेयस्तोत्रमन्त्रस्य भगवान् नारद ऋषेः अनुष्टुपछन्दः छन्दः श्री परमात्मा देवता श्रीदत्तपित्यर्थे जपे विनियोगः जगदुत्पत्तिकर्ते च स्थितिसंहारहितवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तुतेः जरा जराजन्मविनाशाय देहशुद्धीकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोऽस्तुतेः कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय गोत्र विवर्जित पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तुतेः यज्ञभोक्ते च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तुतेः आदौ ब्रह्मा मध्यविष्णु रन्ते देवः सदाशिवाः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोस्तुतेः भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तुतेः दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्म दत्तात्रेय नमोऽस्तुतेः जम्बूद्वीपमहाक्षेत्रमातापुरनिवासिनेः जयमानसतान्देव दत्तात्रेय नमस्तुतेः भिक्षाटनं गृहे ग्रामे पात्रं हेममयंकरेः नानास्वादमयी भिक्षा दत्तात्रेय नमोऽस्तुतेः ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतलेः प्रज्ञानधनबोधाय दत्तात्रेय नमोऽस्तुतेः अवधूतसदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु तेः सत्यं रूप सदाचार सत्यधर्मपरायण सत्याश्रय परोक्षाय दत्तात्रेय नमोऽस्तुतेः शूलहस्तगदापाणे वनमाला सुखन्धर यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोऽस्तुतेः क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तुतेः दत्तविद्याढ्यलक्ष्मीश दत्तसात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेय नमो स्तुतेः शत्रूनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं याति दत्तात्रेय नमोऽस्तु तेः इदं स्तोत्रं महादिव्यं दत्तप्रत्यक्षकारकम् दत्तात्रेयप्रसादच्च नारदेन प्रकीर्तितम् श्रीदत्तात्रेयार्पणमस्तु श्रीगुरुदेवदत्त श्री नारद पुराणे नारद विरचितम दत्तात्रेय स्तोत्र संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद